समर्पयामि नीलदन्तमहाकाय कल्पान्तदानोपमा भैरवाय नमस्तुभ्यं मनोभिरां दातुमर्हसि भैरवाय नमः सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि भोधिपदेव रूपस्त्वं धर्मसाक्षी अभिघ्नविद्यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भवामि तद्देवताभ्यो नमः सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि हरि ओं माद्यौः शान्तिरन्तरिगर्भो शान्तिः गिरिगिरे शान्तिरापः शान्तिरो गणयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पटुभ्यः सुधान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः हरि हिरण्यगर्भाभ्यां नमः सती पुरन्दराभ्यां नमः माता पितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः गुरुदेवताभ्यो नमः देवताभ्यो नमः स्थानदेवताभ्यो नमः वासुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतद्धर्मप्रधानदेवताभ्यो नमः श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः श्रीमुण्डिराजाय नमः सुमुखश्चैकदन्तश्च कविलोकजकर्णकः लम्बोदरस्य विघ्नो विघ्ननाशो विनायकः चन्द्रो गजाननाद्वादशैतानि नामानि अपठे शृणुयादपि विद्यारम्भे प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे दैव विघ्नस्तस्मात्